श्री शनि वज्र पंजर कवचं विनियोगः। ओम अस्य श्री शनैश्चर वज्र पंजर कवचस्य कश्यपरिषहि अनुष्टुप्-छन्दः। श्री शनैश्चर देवता श्री शनैश्चर प्रीत्यर्थे यपे विनियोगः। ऋष्यादिन्यासः श्री कश्यपऋषये नमः शिरसि अनुष्टुप्-छन्दसे नमः मुखे। श्री शनैश्चर देवतायै नमः हृदि श्री शनैश्चर प्रीत्यर्थे जपे विनियोगाय नमः सर्वांगे। ध्यानम् नीलांभरो नीलवपहो किरीटी गृध्रस्थितत्रास्करो धनुष्मान्। चतुर्भुजः सूर्यसुतः प्रसन्नः सदा मम स्याद्वरदः प्रशान्तः। ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जर संज्ञकं। शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः। नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः। नासां वैवस्वतः पातु मुखं मे भास्करः सदा। स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः। स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः। वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा। नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा। उरुममान्तकः पातु यमो यानुयुगं तथा। पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः। अङ्गोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः। इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः। न तस्य जायते पीडा प्रीतो भवति सूर्यजः। व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा। कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः। अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे। कवचं पठते नित्यं न पीडा जायते क्वचित्। इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा। द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा। जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः। इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं। ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत्। कवचं शनिराजस्य सौरेरिदमनुत्तमं। कवचं देवतावासं वज्रपञ्जर संज्ञकं। शनैश्चर प्रीतिकरं सर्व सौभाग्यदायकम्। ॐ श्री शनैश्चरः पातु बालं मे सूर्यनन्दनः।
नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्धौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं
ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्त दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्व सौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा
कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्त दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरुममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्गानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्यये जन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्त दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं ब्रह्मोवाच शृणुष्व मृषयः सर्वे शनिपीडाहरं महत् कवचं शनिराजस्य सौरेरिदमनुत्तमं कवचं देवतावासं वज्रपञ्जरसंज्ञकं शनैश्चरप्रीतिकरं सर्वसौभाग्यदायकम् ॐ श्रीशनैश्चरः पातु बालं मे सूर्यनन्दनः नेत्रेशायात्मजः पातु पातु कर्णौ यमानुजः नासां वैवस्वतः पातु मुखं मे भास्करः सदा स्निग्धकण्ठश्च मे कण्ठं भुजौ पातु महाभुजः स्कन्दौ पातु शनिश्चैव करौ पातु शुभप्रदः वक्षः पातु यमभ्राता
कुक्षिं पात्वसितस्तथा नाभिं गृहे पतहि पातु मन्दः पातु कटिं तथा उरूममान्तकः पातु यमो यानुयुगं तथा पादौ मन्दगतः पातु सर्वाङ्गं पातु पिप्पलः अङ्घोपाङ्घानि सर्वाणि रक्षेण मे सूर्यनन्दनः इत्येतत् कवचं दिव्यं पठे सूर्यसुतस्य यः न तस्य जायते पीडा प्रीतो भवति सूर्यजः व्ययजन्म द्वितीयस्तो मृत्युस्थानगतोऽपि वा कलत्रस्थो गतो वापि सुप्रीतस्तु सदा शनैः अष्टमस्ते सूर्यसुते व्यये जन्म द्वितीयगे कवचं पठते नित्यं न पीडा जायते क्वचित् इत्येतत् कवचं दिव्यं सौरेर्यन्निर्मितं पुरा द्वादशाष्टं जन्मस्थ दोषान्नाश्यते सदा जन्मलग्नस्थितान् दोषान् सर्वान्नाश्यते प्रभुः इति श्रीब्रह्माण्डपुराणे ब्रह्मनारदसंवादे शनिवज्रपञ्जरकवचं